ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनापमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनः शृण्वन् नोदिभिस्सेदसादनम् ॐ श्रीमहागणाधिपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनन्मेव समानय स्वाहा ॐ नमो हेरम्ब मदमोदित मम सर्वसङ्कटं निवारय निवारयं पट्स्वाहा ॐ नमो हेरम्ब मदमोदित मम सर्वसङ्कटं निवारय निवारयं पट्स्वाहा ॐ नमो हेरम्ब मदमोदित मम सर्वसङ्कटं निवारय निवारयं पट्स्वाहा ॐ नमो हेरम्ब मदमोदित मम सर्वसङ्कटं निवारय निवारय हुं पट्स्वाहा ॐ नमो हेरम्ब मदमोदित मम सर्वसङ्कटं निवारय निवारय हुं पट्स्वाहा ॐ नमो हेरम्ब मदमोदित मम सर्वसङ्कटं निवारय निवारय हुं पट्स्वाहा ॐ नमो हेरम्ब मद मोदित मम सर्वसङ्कटं निवारय नमो नमः स्वाहा This dry coconut, put it in the microwave for 30 seconds. Too much bread. ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि
तन्नो दन्ति प्रचोदयात् स्वाहा ॐ एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा ॐ एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा तन्नो दन्ति प्रचोदयात् स्वाहा ॐ एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा ॐ एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा ॐ एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा ॐ एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा ॐ एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा ॐ एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा ॐ एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा ॐ एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा ॐ नमो ओम नमो नमः नमः सिद्धि सिद्धि विनायकाय विनायकाय सर्व सर्व कार्य कार्य कर्त्रे कर्त्रे सर्व सर्व विघ्न विघ्न प्रशमनाय प्रशमनाय सर्व सर्व राज्य राज्य जन जन वश्य वश्य आकर्षणाय आकर्षणाय सर्व सर्व स्त्री स्त्री पुरुष पुरुष आकर्षणाय आकर्षणाय श्रीं श्रीं ओम ओम नमः नमः सद्य महाघनाधिपतये नमः स्वाहा सर्वसिद्धि महाघनाधिपतये इदन्नमः. Next we are doing for the Purnahuti. Stand up. Give me the flowers. Om Atha Purnahuti Kalah. Give me, put it little prasadam also. We can take from there? Yeah. Okay, I know. Will you reach? कशी पोचशील Will you reach? You put it yourself. No. Pull? Just. Okay, yeah, put it. Put it. Ready? Together, okay? Shom Purnagadimaktamam Jahade Sarvam Vaivo Nagadihe Sarvamevapnade Adhajijam Vaivo Nagadihe Asyameva Pratidetade Gananam Tva Ganapatigam Bhavamahe Kavingabena Pamastravastavam Jeshtarajam Brahmanam Brahmanaspadaana Shranbannodiviste Dashadanam Om Sri Mahaganadhipataye Namaha एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ श्रीं ग्रीं ग्रीं ग्लौं गङ्गणपतये वरवरद सर्वजनन्मेव समानाय भूष स्वाहा गन्धर्वकुङ्कुमाक्षतकिताय महापूर्णागतिं समर्पयामि नमः स्वाहा ॐ सप्तते अग्ने समित सप्तजिह्वाः सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्ता युदन्ते सप्तयोनिः आवृणस्वाघृतेन स्वाहाग्नये सप्तवते इदन्न मम कार्यः भवत्य आहुतिहोमं भक्त्वा भूस्वाहा भुवस्वाहा सुवस्वाहा वोर्भवस्वस्वाहा प्रायश्चित्तप्राणायामपरिशेषणम् अतिदे अन्ममग्रस्ताः नमदे अन्ममग्रस्ताः देवदेवतः प्राशाभिवनिप्तमूर्ते नमः दुपदीवात्रम् अक्षधार समर्पयामि दुपदीपानन्दरमाजमनीयं समर्पयामि. You have more fruits? Yeah. ॐ भोर्भवस्वः वनिप्तमूर्ते नमः.
यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनागं महिमानश्चदन्ते यत्र पूर्वे साध्यासन्ति देवाः वृद्धादिगुम्भं संयोजयामि अर्घ्यं दत्त्वा गुष्यादिगुश्च गोत्राप्तं गृहानामकृतिर्जपं सिद्धिर्भवद्मेतेन सुप्रधाता गणेश्वर महागणपते नमः गुण्डादिगुम्भं संयोजयामि अर्घ्यं दत्त्वा ॐ स्वाहा ॐ वनित्तमूर्तये नमः Please repeat. Agnaye namaha. Agnaye namaha. Mantrahinam. Mantrahinam. Kriyahinam. Kriyahinam. Bhaktihinam. Bhaktihinam. Utasana. Utasana. Yaddutanto. Yaddutanto. Maya deva. Maya deva. Paripuranam. Paripuranam. Tatastu me. Tatastu me. Prayachittani. Prayachittani. Aseshani. Aseshani. Tapakkarma. Tapatkarma. Atmakani vai. Atmakani vai. Yani tesham. Yani tesham. अशेषाणाम् अशेषाणां श्री शिव श्री शिव अनु अनु स्मरणं परं स्मरणं परं शिव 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 कृष्ण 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 ॐ अवायुधृताभ्यो नमः ॐ धूपदीपार्थं अक्षतान् समर्पयामि धूपदीपानन्तरमाचमनीयं समर्पयामि ॐ भूर्भुवस्सवः तत्सवितुर्वरेण्यं भर्गो देवस्य धियो यो न प्रचोदयात् अमृतं भवतो अमृतः वस्त्रणमिमं प्राणायत्ताः पानायत्ताः व्यानायत्ताः विदानायत्ताः क्षमानायत्ताः ब्रह्मणेत्ताः मवायुधाभ्यो नमः महागणपते नमः कदलीफलानि महानैवेद्यं निवेदयामि आचमनीयं समर्पयामि निराञ्जनार्थम् अक्षतान् समर्पयामि ॐ please take the flowers योवान् पुष्पं वेद पुष्पवान् प्रजावान् पुष्पमान् भवति चन्द्रमा वापान् पुष्पं पुष्पवान् प्रजावान् पुष्पमान् भवति यजेवं भेत योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आपोवाग्निरायतनम् आयतनवान् भवति यजेवं भेत योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति यजेवं भेत योपामायतनं वेद आयतनवान् भवति असो वै तपन्नपामायतनम् आयतनवान् भवति योमश्यतपदायतनं वेद आयतनवान् भवति आभो वामश्यतपदायतनम् आयतनवान् भवति यजेवं भेत योपामायतनं वेद आयतनवान् भवति ॐ चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति यजेवं भेत योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं भेद योपामायतनं वेद आयतनवान् भवति पर्जन्योपापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं भेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं भेद यो अप्सनाभं प्रतिष्ठितां वेद प्रत्यैव तिष्ठति राजाधिराजाय प्रसिद्ध्यदाहिने नमो भजं वै श्रवणाय कुर्महे शमें कामां कामकामाय मह्यं कामेश्वरा वै श्रवणा दधातु कुबेराज वै श्रवणाय महाराजाय नमः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तरम्भोदराय गदन्धाय विघ्नविनाशिने शिवसुदाय श्रीवरदमूर्तये नमो नमः सिद्धिमहागणपतये नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि Please come do the parikrama 3 times यानि कानि यानि कानि जपाप slowly जपापानि जपापानि जन्मांतर
कृतानि च कृतानि च तानि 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 विनश्यन्ति विनश्यन्ति प्रदक्षिण प्रदक्षिण पते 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 पापोऽहं पापोऽहं पाप पाप कर्मात्मा कर्मात्मा पापात्मा पापात्मा पापशम्भव पापसम्भव त्राहि मा कृपया देव कृपया शरणागतवत्सला निता शरणं नास्ति तमेव शरणं you can open the door, the main door. The glass door too. You have rice flour? You have rice flour, rice flour? Rice flour? Atta? Rice flour and atta. The flame is controlled. Every year it's happened. Yeah. This year only babies. Yeah. Okay, do Saštanga Namaskar. You knee down. Mahaganapataye. महागणपतये Namo Namaha. नमो नमः Saštanga. साष्टांग No. Knee down, madam. Oh, Nida. Knee down. You do full. I do Saštanga. साष्टांग Namaskaran. नमस्कारान् Samarpayami. Stand up and light the diya. Aarti. Dapat kita sama.